श्री आदित्य हृदय स्तोत्रम्। ओम अस्य श्री आदित्य हृदय स्तोत्र मंत्रस्य श्री अगस्त ऋषिः अनुष्टुप् छन्दः श्री आदित्य हृदय भूतो भगवान ब्रह्मा देवता। ओम बीजं रश्मिमतिरेति शक्तिः। ओम तत्सवितुरित्यादि गायत्री कीलकं निरस्ता शेष विघ्नतया ब्रह्म विद्या सिद्धौ सर्वत्र जय सिद्धौ च विनियोगः। ततो युद्ध परिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतस्य समागम्य दृष्टुमभ्यागतो रणम् उपागम्य ब्रवीद्राम मगस्थो भगवान् ऋषिः। राम राम महाबाहु शृणु गुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयस्यसि। आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यमक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विभस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हि स तेजस्वी रश्मिभावनः। एष देवासुरगणा लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या ह्यसिनो मरुतो मनुः वायुर्वह्नि प्रजा प्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिम्रोन्मथनः शम्भुस्त्वष्टा मार्तण्डन् सुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋखयजुः सामपारगः धनुवृष्टिरपां मित्रो विन्ध्यवीथि प्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभौद्भवः नक्षत्रग्रहताराणा मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जय भद्राय हरस्वाय नमो नमः। नमो नमः सहस्रांशु आदित्याय नमो नमः नमग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषाम्पतये नमः तप्तचामीकराभाय वहनये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः
एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदासकृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एषरभिः प्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव पूजस्विनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्ता तदागस्त्यो जगाम च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अथ रविर्वदन् निरीक्ष्य रामं मुदितमना परमं प्रहस्यमाणः निशिचरपदि संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। श्रीसूर्यनारायणस्तोत्रम्। प्रातः काले च यो ब्रह्मा मध्याह्ने विष्णुरुच्यते सायंकाले च यो रुद्रस्तं सूर्यं प्रणतोऽस्म्यहं सृष्टिस्थितिलयादीनां कारणं यस्त्रिमूर्तितः जगदात्मेति यः प्रोक्तस्तं सूर्यं प्रणतोऽस्म्यहम् अंचतीत्यात्मनो लक्ष्मा यस्मिन् स्पष्टं विभासते स्वयं प्रकाशरूपोऽस्यस्तं सूर्यं प्रणतोऽस्म्यहम् बाह्यं बाह्यप्रकाशेन ज्ञानेनैवान्तरं च यः प्रकाशयति विश्वात्मा तं सूर्यं प्रणतोऽस्म्यहम् यं विनैवात्र चैतन्यं न कोऽपि लभते यतः सर्वचैतन्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् क्रियाशक्तिस्तथोत्साहश्चोष्णता प्राणधारणं यस्मात्तेजः प्रेरणा च तं सूर्यं प्रणतोऽस्म्यहम् यस्यैव तपनाद्वृष्टिर्वृष्टिरन्नं ततः प्रजा प्रत्यक्षं दृश्यते लोके तं सूर्यं प्रणतोऽस्म्यहम् सूयते नेन विश्वं यत् सविता तेन कथ्यते सर्वसृष्टेः कारणं यस्तं सूर्यं प्रणतोऽस्म्यहम् सूर्याद्भवन्ति भूतानि सूर्येण पालितानि तु यस्मादुपनिषद्ब्रूते तं सूर्यं प्रणतोऽस्म्यहम् यत्प्रभासान्तिदारात्रौ चन्द्रे तारागणेषु च निखिलं भाति यद्भासा तं सूर्यं प्रणतोऽस्म्यहम् आदित्योऽसौ यतो ब्रह्मा श्रुतिर्भिर्गीयते मुहुः एवमेवाद्वयं तस्मात् तं सूर्यं प्रणतोऽस्म्यहम् मृत्युर्मामृतं यस्तु तमसो ज्योतिरुत्तमं गमयत्यसतः सच्च तं सूर्यं प्रणतोऽस्म्यहम् य ओमेति स्वरन्नेति स सूर्य इति कथ्यते स्वरूपं योधि सत्येवं तं सूर्यं प्रणतोऽस्म्यहम् रज्जुसर्पस्य यर्जुरिः सत्यरूपं यथा तथा विश्वस्य सत्त्वरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् यथैकस्मिन् द्विवचन्द्रस्त्वं तथैवाज्ञानयोगतः यस्मिन् जीवेश्वराभास तं सूर्यं प्रणतोऽस्म्यहम् तथैव व्योम्निनीलत्वं यथा नीलं मरुस्थले
यस्मिन् माया तथा मिथ्या तं सूर्यं प्रणतोऽस्म्यहम् प्रद्योतनाशखद्योतो लोकबन्धुस्त्रयीं तनुः इत्यादि नाम धर्तायस्तं सूर्यं प्रणतोऽस्म्यहम् मित्राय रवये तुभ्यं सूर्ययामित तेजसे नमो भ्राजिष्णवे तुभ्यं भानवे विश्वहेतवे खगाय पूषणे भर्गाय स्वर्णगर्भाय ते नमः नमो मरीचये तुभ्यं आदित्याय नमो नमः दिवाकराय चार्काय सवित्रे भास्कराय च नमो ज्योतिः स्वरूपाय नमो वैजातवेधसे सहस्ररश्मये तुभ्यं घृणिने च नमो नमः हिरण्यमयाय दिव्याय नमो वै विश्वचक्षुषे मार्ताण्डाय नमस्तुभ्यं नमोद्युमणे निशां चैतन्याय नमस्तुभ्यं विश्वप्राणाय ते नमः नमस्ते ब्रह्मरूपाय नमस्ते कर्मसाक्षिणे नमो अज्ञानविनाशाय नमो ज्ञानप्रदाय च पाहि मे पुरतो नित्यं पृष्ठतोऽधस्तथोर्ध्वतः वामस्तसव्यतश्चैव सर्वतः पाहि मे सदा अहं त्वं च त्वमेवाहं ब्रह्मणश्चैकरूपतः अवयोरन्तरं नास्ति चैवां संचित् सुखात्मकौ श्रीगणपति अथर्वशीर्षं हरिः ओं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् औपश्चात्तात् औपुरस्तात् औत्तरात्तात् औदक्षिणात्तात् औचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तु जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं वस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरूं गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं कारेण रिद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तरूपम् बिन्दरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सहसा गणेशविद्या गणकऋषिः निसृग्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः
एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तिर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते सुलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतदर्थौ शीर्षां योधीति स ब्रह्म भूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात् प्रमुच्यते सायमधियानो दिवस्कृतं पापं नाशयति प्रातर्धियानो रात्रि कृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्र धियानो अपिघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षमशिष्याय न देयं यो यदि मोहात् दास्यति स पापीयान् भवति सहस्रावर्तनात् यं यं कामधीति तं तमनेन साधयेत् अनेन गणपतिं भिषिञ्चति स वाग्मी भवति चतुर्थ्यामनश्नं जपति स विद्यावान् भवति स यशोवान् भवति इत्यथर्वणवाक्यं ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचनेति यो दुर्वान् कुरेर्यजति स वैश्रवणोपमो भवति यो लाजिर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साध्यसमितिभिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यक् गृहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधो वा जपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते सा सर्वविद् भवति सा सर्वविद् भवति एवं वेद इत्युपनिषत्। श्री आदित्य हृदय स्तोत्रम्। ओम अस्य श्री आदित्य हृदय स्तोत्र मंत्रस्य श्री अगस्त ऋषिः अनुष्टुप् छन्दः श्री आदित्य हृदय भूतो भगवान् ब्रह्मा देवता ओम बीजं रश्मिमतिरेति शक्तिः ओम तत्सवितुरित्यादि गायत्री कीलकं निरस्ता शेष विघ्नतया ब्रह्म विद्या सिद्धौ सर्वत्र जय सिद्धौ च विनियोगः ततो युद्ध परिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतस्य समागम्य दृष्टुमभ्यागतो रणम् उपागम्य ब्रवीद्राम मगस्थो भगवान् ऋषिः राम राम महाबाहु शृणु गुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयस्यसि आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यमक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं
रश्मिमन्तां समुद्यन्तां देवासुरनमस्कृतां पूजयस्व विभस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हि स तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्धः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या ह्यश्विनो मरुतो मनुः वायुर्वह्नि प्रजा प्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिम्रोन्मथनः शम्भुस्त्वष्टा मार्तण्डन्सुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋखयजुः सामपारगः धनुवृष्टिरपां मित्रो विन्ध्यवीथि प्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभौद्भवः नक्षत्रग्रहताराणा मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जय भद्राय हरस्वाय नमो नमः नमो नमः सहस्रांशु आदित्याय नमो नमः नमग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषाम्पतये नमः तप्तचामीकराभाय वहनये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदासकृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव पूजस्विनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्ता तदागस्त्यो जगाम च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अथ रविर्वदन् निरीक्ष्य रामं मुदितमना परमं प्रहस्यमाणः निशिचरपदि संशयं विदित्वा
सुरगणमध्यगतो वचस्त्वरेति। श्रीसूर्यनारायणस्तोत्रम्। प्रातः काले च यो ब्रह्मा मध्याह्ने विष्णुरुच्यते सायंकाले च यो रुद्रस्तं सूर्यं प्रणतोऽस्म्यहम्। सृष्टिस्थितिलयादीनां कारणं यस्त्रिमूर्तितः जगदात्मेति यः प्रोक्तस्तं सूर्यं प्रणतोऽस्म्यहम्। अंचतीत्यात्मनो लक्ष्मा यस्मिन् स्पष्टं विभासते स्वयं प्रकाशरूपोऽस्यस्तं सूर्यं प्रणतोऽस्म्यहम्। बाह्यं बाह्यप्रकाशेन ज्ञानेनैवान्तरं च यः प्रकाशयति विश्वात्मा तं सूर्यं प्रणतोऽस्म्यहम्। यं विनैवात्र चैतन्यं न कोऽपि लभते यतः सर्वचैतन्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। क्रियाशक्तिस्तथोत्साहश्चोष्णता प्राणधारणं यस्मात्तेजः प्रेरणा च तं सूर्यं प्रणतोऽस्म्यहम्। यस्यैव तपनाद्वृष्टिर्वृष्टिरन्नं ततः प्रजा प्रत्यक्षं दृश्यते लोके तं सूर्यं प्रणतोऽस्म्यहम्। सूयतेनेन विश्वं यत् सविता तेन कथ्यते सर्वसृष्टेः कारणं यस्तं सूर्यं प्रणतोऽस्म्यहम्। सूर्याद्भवन्ति भूतानि सूर्येण पालितानि तु यस्मादुपनिषद्ब्रूते तं सूर्यं प्रणतोऽस्म्यहम्। यत्प्रभासान्तिदारात्रौ चन्द्रे तारागणेषु च निखिलं भाति यद्भासा तं सूर्यं प्रणतोऽस्म्यहम्। आदित्योऽसौ यतो ब्रह्मा श्रुतिर्भिर्गीयते मुहुः एवमेवाद्वयं तस्मात् तं सूर्यं प्रणतोऽस्म्यहम्। मृत्युर्मामृतं यस्तु तमसो ज्योतिरुत्तमं गमयत्यसतः सच्च तं सूर्यं प्रणतोऽस्म्यहम्। य ओमेति स्वरन्नेति स सूर्य इति कथ्यते स्वरूपं योदिशत्येवं तं सूर्यं प्रणतोऽस्म्यहम्। रज्जुसर्पस्य यर्जुरिः सत्यरूपं यथा तथा विश्वस्य सत्त्वरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। यथैकस्मिन् द्विवचन्द्रस्त्वं तथैवाज्ञानयोगतः यस्मिन् जीवेश्वराभास तं सूर्यं प्रणतोऽस्म्यहम्। तथैव व्योम्निनीलत्वं यथा नीलं मरुस्थले यस्मिन् माया तथा मिथ्या तं सूर्यं प्रणतोऽस्म्यहम्। प्रद्योतनाशखद्योतो लोकबन्धुस्त्रयीं तनुः इत्यादि नामधर्ता यस्तं सूर्यं प्रणतोऽस्म्यहम्। मित्राय रवये तुभ्यं सूर्ययामिततेजसे नमो भ्राजिष्णवे तुभ्यं भानवे विश्वहेतवे। खगाय पूषणे भर्गाय स्वर्णगर्भाय ते नमः। नमो मरीचये तुभ्यं आदित्याय नमो नमः। दिवाकराय चार्काय सवित्रे भास्कराय च नमो ज्योतिः स्वरूपाय नमो वैजातवेधसे। सहस्ररश्मये तुभ्यं घृणिने च नमो नमः। हिरण्यमयाय दिव्याय नमो वै विश्वचक्षुषे। मार्ताण्डाय नमस्तुभ्यं नमोद्युमणे निशां। चैतन्याय नमस्तुभ्यं विश्वप्राणाय ते नमः। नमस्ते ब्रह्मरूपाय नमस्ते कर्मसाक्षिणे। नमो अज्ञानविनाशाय नमो ज्ञानप्रदाय च। पाहि मे पुरतो नित्यं पृष्ठतोऽधस्तथोर्ध्वतः वामस्तसव्यतश्चैव सर्वतः पाहि मे सदा। अहं त्वं च त्वमेवाहं ब्रह्मणश्चैकरूपतः
अभयोरन्तरं नास्ति चैवां संचित् सुखात्मकौ। श्रीगणपति अथर्वशीर्षम्। हरिः ओम्। नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि। त्वमेव केवलं कर्तासि। त्वमेव केवलं धर्तासि। त्वमेव केवलं हर्तासि। त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि। अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् औपश्चात्तात् औपुरस्तात् औत्तरात्तात् औदक्षिणात्तात् औचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः। त्वं सच्चिदानन्दादितीयोऽसि। त्वं प्रत्यक्षं ब्रह्मासि। त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्तु जायते। सर्वं जगदिदं त्वत्तिष्ठति। सर्वं जगदिदं त्वयि लयमिष्यति। सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः। त्वं चत्वारि वाक्पदानि। त्वं गुणत्रयातीतः। त्वं वस्थात्रयातीतः। त्वं देहत्रयातीतः। त्वं कालत्रयातीतः। त्वं मूलाधारस्थितोऽसि नित्यं। त्वं शक्तित्रयात्मकः। त्वं योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरूं। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं कारेण रिद्धम्। एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तरूपम् बिन्दरुत्तररूपम्। नादः सन्धानं संहिता सन्धिः सहसा गणेशविद्या गणकऋषिः निसृग्गायत्री छन्दः गणपतिर्देवता। ॐ गङ्गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तिर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात्परम्। एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते सुलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतदर्थौ शीर्षां योधीति स ब्रह्म भूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात् प्रमुच्यते सायमधियानो दिवस्कृतं पापं नाशयति प्रातर्धियानो रात्रि कृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्र धियानो अपिघ्नो भवति धर्मार्थकाममोक्षं च विन्दति
इदम् अथर्वशीर्षमशिष्याय न देयम् यो यदि मोहाद्दास्यति स पापीयान् भवति सहस्रावर्तनात् यं यं कामधीति तं तमनेन साधयेत् अनेन गणपतिं भिषिञ्चति स वाग्मी भवति चतुर्थ्या मनश्नन् जपति स विद्यावान् भवति स यशोवान् भवति इत्यथर्वणवाक्यं ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचनेति यो दुर्वान् कुरेर्यजति स वैश्रवणोपमो भवति यो लाजिर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साध्यसमितिभिर्यजति स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणान् सम्यक् गृहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधो वा जपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते सा सर्वविद् भवति सा सर्वविद् भवति एवं वेद इत्युपनिषत्। श्री आदित्य हृदय स्तोत्रम्। ओम अस्य श्री आदित्य हृदय स्तोत्र मंत्रस्य श्री अगस्त्य ऋषिः अनुष्टुप् छन्दः श्री आदित्य हृदय भूतो भगवान् ब्रह्मा देवता ओम बीजं रश्मिमतिरेति शक्तिः ओम तत्सवितुरित्यादि गायत्री कीलकं निरस्ता शेष विघ्नतया ब्रह्म विद्या सिद्धौ सर्वत्र जय सिद्धौ च विनियोगः ततो युद्ध परिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतस्य समागम्य दृष्टुमभ्यागतो रणम् उपागम्य ब्रवीद्राम मगस्तो भगवान् ऋषिः राम राम महाबाहु शृणु गुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयस्यसि आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यमक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विभस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हि स तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्धः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या ह्यसिनो मरुतो मनुः वायुर्वह्नि प्रजा प्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिम्रोन्मथनः शम्भुस्त्वष्टा मार्तण्डन्सुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋखयजुः सामपारगः धनुवृष्टिरपां मित्रो विन्ध्यवीथि प्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा
रक्तः सर्वभूद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हरस्वाय नमो नमः। नमो नमः सहस्रांशु आदित्याय नमो नमः नमग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषाम्पतये नमः तप्तचामीकराभाय वहनये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदासकृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव पूजस्विनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्ता तदागस्त्यो जगाम च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अथ रविर्वदन् निरीक्ष्य रामं मुदितमना परमं प्रहस्यमाणः निशिचरपदि संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। श्रीसूर्यनारायण स्तोत्रम्। प्रातः काले च यो ब्रह्मा मध्याह्ने विष्णुरुच्यते सायंकाले च यो रुद्रस्तं सूर्यं प्रणतोऽस्म्यहम् सृष्टिस्थितिलयादीनां कारणं यस्त्रिमूर्तितः जगदात्मेति यः प्रोक्तस्तं सूर्यं प्रणतोऽस्म्यहम् अंचतीत्यात्मनो लक्ष्मा यस्मिन् स्पष्टं विभासते स्वयं प्रकाशरूपोऽस्यस्तं सूर्यं प्रणतोऽस्म्यहम् बाह्यं बाह्यप्रकाशेन ज्ञानेनैवान्तरं च यः प्रकाशयति विश्वात्मा तं सूर्यं प्रणतोऽस्म्यहम् यं विनैवात्र चैतन्यं न कोऽपि लभते यतः सर्वचैतन्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् क्रियाशक्तिस्तथोत्साहश्चोष्णता प्राणधारणं यस्मात्तेजः प्रेरणा च तं सूर्यं प्रणतोऽस्म्यहम् यस्यैव तपनाद्वृष्टिर्वृष्टिरन्नं ततः प्रजा प्रत्यक्षं दृश्यते लोके तं सूर्यं प्रणतोऽस्म्यहम् सूयते नेन विश्वं यत् सविता तेन कथ्यते
सर्वसृष्टेः कारणं यस्तं सूर्यं प्रणतोऽस्म्यहम्। सूर्याद्भवन्ति भूतानि सूर्येण पालितानि तु। यस्मादुपनिषद्ब्रूते तं सूर्यं प्रणतोऽस्म्यहम्। यत्प्रभासान्ति रात्रौ चन्द्रे तारागणेषु च। निखिलं भाति यद्भासा तं सूर्यं प्रणतोऽस्म्यहम्। आदित्योऽसौ यतो ब्रह्मा श्रुतिभिर्गीयते मुहुः। एवमेवाद्वयं तस्मात् तं सूर्यं प्रणतोऽस्म्यहम्। मृत्युर्मामृतं यस्तु तमसो ज्योतिरुत्तमम्। गमयत्यसतः सच्च तं सूर्यं प्रणतोऽस्म्यहम्। य ओमेति स्वरन्नेति स सूर्य इति कथ्यते। स्वरूपं योदिशत्येवं तं सूर्यं प्रणतोऽस्म्यहम्। रज्जुसर्पस्य यर्जुरिः सत्यरूपं यथा तथा विश्वस्य सत्त्वरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। यथैकस्मिन् द्विवचन्द्रस्त्वं तथैवाज्ञानयोगतः। यस्मिन् जीवेश्वराभास तं सूर्यं प्रणतोऽस्म्यहम्। तथैव व्योम्निनीलत्वं यथा नीलं मरुस्थले। यस्मिन् माया तथा मिथ्या तं सूर्यं प्रणतोऽस्म्यहम्। प्रद्योतनाशखद्योतो लोकबन्धुस्त्रयीं तनुः इत्यादि नामधर्ता यस्तं सूर्यं प्रणतोऽस्म्यहम्। मित्राय रवये तुभ्यं सूर्ययामित तेजसे। नमो भ्राजिष्णवे तुभ्यं भानवे विश्वहेतवे। खगाय पूषणे भर्गाय स्वर्णगर्भाय ते नमः। नमो मरीचये तुभ्यं आदित्याय नमो नमः। दिवाकराय चार्काय सवित्रे भास्कराय च नमो ज्योतिः स्वरूपाय नमो वैजातवेधसे। सहस्ररश्मये तुभ्यं घृणिने च नमो नमः। हिरण्यमयाय दिव्याय नमो वै विश्वचक्षुषे। मार्ताण्डाय नमस्तुभ्यं नमो द्युमणे निशां। चैतन्याय नमस्तुभ्यं विश्वप्राणाय ते नमः। नमस्ते ब्रह्मरूपाय नमस्ते कर्मसाक्षिणे। नमो अज्ञानविनाशाय नमो ज्ञानप्रदाय च। पाहि मे पुरतो नित्यं पृष्ठतो धस्तथोर्ध्वतः। वामस्तसव्यतश्चैव सर्वतः पाहि मे सदा। अहं त्वं च त्वमेवाहं ब्रह्मणश्चैकरूपतः। अवयोरन्तरं नास्ति चैवां संचित् सुखात्मकौ। श्रीगणपति अथर्वशीर्षम्। हरिः ओं। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि। त्वमेव केवलं कर्तासि। त्वमेव केवलं धर्तासि। त्वमेव केवलं हर्तासि। त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि। अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम्। औपश्चात्तात् औपुरस्तात् औत्तरात्तात् औदक्षिणात्तात् औचोर्ध्वात्तात् अवाधरात्तात्। सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः। त्वं सच्चिदानन्दादितीयोऽसि। त्वं प्रत्यक्षं ब्रह्मासि। त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्तो जायते। सर्वं जगदिदं त्वत्तिष्ठति।
सर्वं जगदिदं त्वयि लयमिष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं वस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरूं गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं कारेण रिद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तरूपम् बिन्दरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सहसा गणेश विद्या गणकऋषिः निसृग्गायत्री छन्दः गणपतिर्देवता ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तिर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पं कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनाम्बरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते सुलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः एतदर्थौ शीर्षां योधीति स ब्रह्म भूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात् प्रमुच्यते सायमधियानो दिवस्कृतं पापं नाशयति प्रातर्धियानो रात्रि कृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्राधियानो अपिघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इदम् अथर्वशीर्षमशिष्याय न देयं यो यदि मोहाद्दास्यति स पापीयान् भवति सहस्रावर्तनात् यं यं कामधीति तं तमनेन साधयेत् अनेन गणपतिं भिषिञ्चति स वाग्मी भवति चतुर्था मनश्नन् जपति स विद्यावान् भवति स यशोवान् भवति इत्यथर्वणवाक्यं ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचनेति यो दुर्वान् कुरेर्यजति स वैश्रवणोपमो भवति यो लाजिर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साध्यसमितिभिर्यजति स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणान् सम्यग्राहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधो वा जपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते सा सर्वविद् भवति सा सर्वविद् भवति एवं वेद इत्युपनिषत्। श्री आदित्य हृदय स्तोत्रम्। ओम अस्य श्री
आदित्यहृदयस्तोत्रमन्त्रस्य श्री अगस्त्य ऋषिः अनुष्टुप् छन्दः श्री आदित्यहृदय भूतो भगवान् ब्रह्मा देवता ओम बीजं रश्मिमतिरिति शक्तिः ओम तत्सवितुरित्यादि गायत्री कीलकं निरस्ता शेष विघ्नतया ब्रह्म विद्या सिद्धौ सर्वत्र जय सिद्धौ च विनियोगः ततो युद्ध परिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतस्य समागम्य दृष्टुमभ्यागतो रणम् उपागम्य ब्रवीद्राम मगस्थो भगवान् ऋषिः राम राम महाबाहु शृणु गुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयस्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यमक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विभस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हि स तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्धः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या ह्यसिनो मरुतो मनुः वायुर्वह्नि प्रजा प्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिम्रोन्मथनः शम्भुस्त्वष्टा मार्तण्डन् सुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋखयजुः सामपारगः धनुवृष्टिरपां मित्रो विन्ध्यवीथि प्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभौद्भवः नक्षत्रग्रहताराणा मधिपो विश्वभावनः तेजसामभि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जय भद्राय हरस्वाय नमो नमः नमो नमः सहस्रांशु आदित्याय नमो नमः नमग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषाम्पतये नमः तप्तचामीकराभाय वहनये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः
एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदासकृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एषारभिः प्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव पूजस्विनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्ता तदागस्त्यो जगाम च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अथ रविर्वदन् निरीक्ष्य रामं मुदितमना परमं प्रहस्यमाणः निशिचरपदि संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। श्रीसूर्यनारायणस्तोत्रम्। प्रातः काले च यो ब्रह्मा मध्याह्ने विष्णुरुच्यते सायंकाले च यो रुद्रस्तं सूर्यं प्रणतोऽस्म्यहं सृष्टिस्थितिलयादीनां कारणं यस्त्रिमूर्तितः जगदात्मेति यः प्रोक्तस्तं सूर्यं प्रणतोऽस्म्यहम् अंचतीत्यात्मनो लक्ष्मा यस्मिन् स्पष्टं विभासते स्वयं प्रकाशरूपोऽस्यस्तं सूर्यं प्रणतोऽस्म्यहम् बाह्यं बाह्यप्रकाशेन ज्ञानेनैवान्तरं च यः प्रकाशयति विश्वात्मा तं सूर्यं प्रणतोऽस्म्यहम् यं विनैवात्र चैतन्यं न कोऽपि लभते यतः सर्वचैतन्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् क्रियाशक्तिस्तथोत्साहश्चोष्णता प्राणधारणं यस्मात्तेजः प्रेरणा च तं सूर्यं प्रणतोऽस्म्यहम् यस्यैव तपनाद्वृष्टिर्वृष्टिरन्नं ततः प्रजा प्रत्यक्षं दृश्यते लोके तं सूर्यं प्रणतोऽस्म्यहम् सूयते नेन विश्वं यत् सविता तेन कथ्यते सर्वसृष्टेः कारणं यस्तं सूर्यं प्रणतोऽस्म्यहम् सूर्याद्भवन्ति भूतानि सूर्येण पालितानि तु यस्मादुपनिषद्ब्रूते तं सूर्यं प्रणतोऽस्म्यहम् यत्प्रभासान्तिदारात्रौ चन्द्रे तारागणेषु च निखिलं भाति यद्भासा तं सूर्यं प्रणतोऽस्म्यहम् आदित्योऽसौ यतो ब्रह्मा श्रुतिर्भिर्गीयते मुहुः एवमेवाद्वयं तस्मात् तं सूर्यं प्रणतोऽस्म्यहम् मृत्युर्मामृतं यस्तु तमसो ज्योतिरुत्तमं गमयत्यसतः सच्च तं सूर्यं प्रणतोऽस्म्यहम् य ओमेति स्वरन्नेति स सूर्य इति कथ्यते स्वरूपं योधि सत्येवं तं सूर्यं प्रणतोऽस्म्यहम् रज्जुसर्पस्य यर्जुरिः सत्यरूपं यथा तथा विश्वस्य सत्त्वरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् यथैकस्मिन् द्विवचन्द्रस्त्वं तथैवाज्ञानयोगतः यस्मिन् जीवेश्वराभास तं सूर्यं प्रणतोऽस्म्यहम् तथैव व्योम्निनीलत्वं यथा नीलं मरुस्थले यस्मिन् माया तथा मिथ्या तं सूर्यं प्रणतोऽस्म्यहम्
प्रद्योतनाशखद्योतो लोकबन्धुस्त्रयीं तनुः इत्यादि नाम धर्तायस्तं सूर्यं प्रणतोऽस्म्यहं मित्राय रवये तुभ्यं सूर्ययामित तेजसे नमो भ्राजिष्णवे तुभ्यं भानवे विश्वहेतवे खगाय पूषणे भर्गाय स्वर्णगर्भाय ते नमः नमो मरीचये तुभ्यं आदित्याय नमो नमः दिवाकराय चार्काय सवित्रे भास्कराय च नमो ज्योतिः स्वरूपाय नमो वैजातवेधसे सहस्ररश्मये तुभ्यं घृणिने च नमो नमः हिरण्यमयाय दिव्याय नमो वै विश्वचक्षुषे मार्ताण्डाय नमस्तुभ्यं नमोद्युमणे निशां चैतन्याय नमस्तुभ्यं विश्वप्राणाय ते नमः नमस्ते ब्रह्मरूपाय नमस्ते कर्मसाक्षिणे नमो अज्ञानविनाशाय नमो ज्ञानप्रदाय च पाहि मे पुरतो नित्यं पृष्ठतोऽधस्तथोर्ध्वतः वामस्तसव्यतश्चैव सर्वतः पाहि मे सदा अहं त्वं च त्वमेवाहं ब्रह्मणश्चैकरूपतः अवयोरन्तरं नास्ति चैवां संचित् सुखात्मकौ श्रीगणपति अथर्वशीर्षं हरिः ओं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् औपश्चात्तात् औपुरस्तात् औत्तरात्तात् औदक्षिणात्तात् औचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तु जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं वस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरूं गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं कारेण रिद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तरूपम् बिन्दरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सहसा गणेश विद्या गणकऋषिः निसृग्गायत्री छन्दः गणपतिर्देवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि
तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं ह्रदं च वरदं हस्तिर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते सुलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतदर्थौ शीर्षां योधीति स ब्रह्म भूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात् प्रमुच्यते सायमधियानो दिवस्कृतं पापं नाशयति प्रातर्धियानो रात्रि कृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्र धियानो अपिघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षमशिष्याय न देयं यो यदि मोहात् दास्यति स पापीयान् भवति सहस्रावर्तनात् यं यं कामधीति तं तमनेन साधयेत् अनेन गणपतिं भिषिञ्चति स वाग्मी भवति चतुर्थ्यामनश्नं जपति स विद्यावान् भवति स यशोवान् भवति इत्यथर्वणवाक्यं ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचनेति यो दुर्वान् कुरेर्यजति स वैश्रवणोपमो भवति यो लाजिर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साध्यसमितिभिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यग्राहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधो वा जपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते सा सर्वविद् भवति सा सर्वविद् भवति एवं वेद इत्युपनिषत्।